ॐ श्री गणेशाय नमः। श्रीरामाष्टकम्। कृतार्थदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघोत्तमाष्टकं पठन्निरन्तरं भयं भवोद्भवं न विन्दते। तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघोत्तमाष्टकं पठन्निरन्तरं भयं भवोद्भवं न विन्दते। तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं
करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं
कपीप्सितार्थवर्षणम् स्वबन्धुशोककर्षणम् नमामि राममीश्वरम् गतारिराज्यरक्षणम् प्रजाजनार्तिभक्षणम् कृतास्तमोहलक्षणम् नमामि राममीश्वरम् हृताखिलाचलाभरम् स्वधामनीतनागरम् जगत्तमोदिवाकरम् नमामि राममीश्वरम् इदं समाहितात्मना नरोरगोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरोरगोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरोरगोत्तमाष्टकम्
पठन् निरन्तरं भयं भवोद्भवं न विन्दते। तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन् निरन्तरं भयं भवोद्भवं न विन्दते। तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्। कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम्। प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम्। विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम्। गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम्। हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम्। इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन् निरन्तरं भयं भवोद्भवं न विन्दते। तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम्। मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम्। स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम्।
कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरोरगोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करे सुचापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरोरगोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करे सुचापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं
प्रजाजनार्तिभक्षणम् कृतास्तमोहलक्षणम् नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरम् जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धकीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते तार्तदेववन्दनं दिनेशवंशनन्दनं
सुशोभिभालचन्दनं नमामि राममीश्वरम् मुनीन्द्रयज्ञकारकं शिलाविपत्तिहारकं महाधनुर्विदारकं नमामि राममीश्वरम् स्वतात्तवाक्यकारिणं तपोवने विहारिणं करेषु चापधारिणं नमामि राममीश्वरम् कुरङ्गमुक्तसायकं जटायुमोक्षदायकं प्रविद्धगीशनायकं नमामि राममीश्वरम् प्लवङ्गसङ्गसम्मतिं निबद्धनिम्नगापतिं दशास्य वंशसङ्क्षतिं नमामि राममीश्वरम् विदीनदेवहर्षणं कपीप्सितार्थवर्षणं स्वबन्धुशोककर्षणं नमामि राममीश्वरम् गतारिराज्यरक्षणं प्रजाजनार्तिभक्षणं कृतास्तमोहलक्षणं नमामि राममीश्वरम् हृताखिलाचलाभरं स्वधामनीतनागरं जगत्तमोदिवाकरं नमामि राममीश्वरम् इदं समाहितात्मना नरो रघोत्तमाष्टकम् पठन्निरन्तरं भयं भवोद्भवं न विन्दते।